वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्री गुरुभ्यो नमः। वंदे संस्कृतमातरं। सर्वेषां शुभसायं नमांसि। अद्य अन्ताराष्ट्रीय योग दिवसः, योगदिनं। सप्तवर्षात् पूर्वं जून 21तमे दिनाङ्के सर्वत्र योगदिवसः अथवा योगदिनम् इति आचरणीयम् इति अङ्गीकृतम्। अस्माकं प्रधानमन्त्रिणः विशेष योगदानमस्ति। योग इति पदं वयं बहुधा उपयोगं कुर्मः। उपयोग पुनः तत्र युज् इति धातुः। अत्र योग इति सामान्यतया यस्य कस्यापि यूनियन् भवति, यूनिटी योजयति। संस्कृतस्य तथा योगस्य तु अविनाभावसम्बन्धः अस्ति। यतः योगः संस्कृतमातुः पुत्रः। संस्कृतं विना योगः नास्त्येव। तत्र कारणम् एवम् अस्ति। योगसूत्राणां पतञ्जलि महर्षिः योगसूत्राणि विरचितवान्। तत्सर्वं संस्कृतभाषायाम् एव अस्ति। अतः इदानीं योग इति शब्देन केवलम् आसन प्राणायाम विषये जनाः योग इत्युक्ते केवलम् एतद्वयम् इति चिन्तयन्ति। किन्तु योगसूत्राणि तद् बहुधा अस्ति। इट् इस् लैक् टिप् आफ् द ऐस्बर्ग्। योगः आसनं प्राणायाम इति यद् वयं योग इति आह्वयामः। अतः मूलग्रन्थः संस्कृतभाषया एव रचितमस्ति। योगशास्त्रस्य सम्पूर्णज्ञानं प्राप्तुं संस्कृतस्य अध्ययनम् अत्यावश्यकम् अस्ति। अतः अनूदितग्रन्थाः बहवः सन्ति। देर् आर् मेनी ट्रान्स्लेटेड् वर्षन्स्। किन्तु मूलग्रन्थः संस्कृतेन अस्ति इति कारणात् योगशास्त्रं ये पठितुम् अधिक अभ्यासं कर्तुम् इच्छन्ति संस्कृतज्ञानम् अनिवार्यम्, अत्यावश्यकं च। पुनः पतञ्जलि महर्षेः मालविकाग्निमित्रस्य बादरायणसम्बन्धः अस्ति। बादरायणसम्बन्धः इति प्रायः कन्नड ये कर्णाटके जनाः सन्ति, मम समकालीनाः प्रायः श्रुतवन्तः इति मन्ये। तत्र एका लघुकथा अस्ति बादरायणसम्बन्धविषये। एकः यात्रिकः शकटिकायाम् इन् हिस् बुलक् कार्ट् सः व्यापारी आसीत्। अन्यत्र गतवान्। सः गन्तुम् आरब्धवान्। ग्रीष्मकालः, बहु आतपः आसीत्। सः अतीव श्रान्तः। एकं गृहं दृष्टवान्। गृहस्य पुरतः एकः वृक्षः आसीत्। सः किं कृतवान्? स्वस्य शकटस्य सः धेनुः अस्ति खलु, गौः, तम् अथवा वृषभः तं तत्र वृक्षं शकटम् एव वृक्षं प्रति बद्ध्वा अनन्तरं गृहं गतवान्। गृहस्वामी अतिथिः एषः ग्रीष्मकाले आगतवान् अस्ति। अतीव श्रान्तः अपि अस्ति। प्रथमं सः पातुं जलं दत्तवान्। अनन्तरम् अन्तः आहूय भोजनमपि दत्तवान्। पूर्वं किमपि न पृष्टवान्। अनन्तरं सः तस्य कुत्रत्यः, कुत्र गच्छन् अस्ति, किं नाम, एवं भोजनानन्तरं गृहस्वामी तं यात्रिकं पृष्टवान्। तदा यात्रिकः उक्तवान्, अस्माकं बदरीचक्रं युष्माकं बदरीतरुः
बाधरायण संबंधात् यूयं यूयं वयं वयम् इति उक्तवान् इति उक्त्वा हसितवान्। कः अर्थः? यात्रिकस्य शकटयानम् अस्ति। शकटयाने चक्रं भवति। तत् चक्रं बदरीवृक्ष वृक्षात् तद् दारु भवति खलु, तेन कृतं चक्रं. The wooden wheel was made from that badari tree. Badari is the name of a tree. In Kannada it is called Yelachi. Sankranti parvana samaye tasya phalani tesham tad vinimayah bhavati tata. Badari iti vriksha visheshah. Astu सः यात्रिकः वदति अस्माकं बदरी चक्रं मम शकटस्य चक्रं बदरी वृक्षात् कृतं। युष्माकं बदरी तरुः भवतः गृहस्य पुरतः बदरी वृक्षः अस्ति। बादरायण संबंधः बदरी तस्य तद्धितरूपं बादरायणं भवति। बादरायण संबंधात् वयं बद्धाः नो चेत् यूयं यूयं वयं वयं। केवलं तेन आधारेण वयं सम्बन्धिनः नो चेत् किमपि नास्ति इति। इदानीं that बादरायण संबंध has become like an idiom, a phrase. कमपि पृच्छति कः सः इति पृच्छति, सः वदति ओ सः बादरायण संबंधः इत्युक्ते किमपि very very light. If you trace back, then you will find some relationship. अथवा संबंधः तु अस्ति एव अत्र बदरी वृक्षः उभयत्र संबंधः। एतादृश संबंधानां बादरायण संबंध इति इदानीं लोकरूढिः अस्ति। संस्कृत पतञ्जलि महर्षेः मालविकाग्निमित्रस्य बादरायण संबंधः अस्ति। इतोपि अधिकमेव अस्ति इति चिन्तयामि, यतः मालविकाग्निमित्र is a semi historical play. एतत् शुंग वंशीयानां कथा। कालिदासः मध्ये स्वकल्पनाम् अपि तत्र योजयित्वा अधिकम् एतदेव नाटकरूपेण कृतवान् अस्ति। प्रधानतया पुष्यमित्रशृङ्गः तस्य पुत्रः अग्निमित्रः द्वावपि शुंगवंशीयो एव। पाणिनिः पतञ्जलि महर्षिः एतौ पुष्यमित्रस्य समकालीनौ। Actually, this Shunga Vamsha has been a many forms of art flourished, and even this Yoga Sutra, Ayurveda Sutra, Patanjali's contribution has been very immense. Tasya Ayurveda Shastrena Daihika Arogyasya Vishaya Sah Likitavan asti, Yoga Sutranam Rachanena Shariras सत्यम् आयुर्वेदेन शरीरस्य आरोग्यं, योगेन न केवलं शरीरस्य आध्यात्मिक तद् योग इति शब्देन एव भवति मनसः तथा शरीरस्य तद् इट्स् an overall or holistic approach. अनन्तरम् व्याकरणग्रन्थं महाभाष्यं रचितवान् अस्ति। तेन किं भवति, वाचः संस्कारः भवति। सो सोशल हेल्थ, स्पिरिचुअल हेल्थ, फिजिकल हेल्थ एवं त्रयाणामपि तस्य योगदानम् अस्ति। सः पुष्यमित्रशृङ्गस्य आस्थाने इति न, he under his patronage पतञ्जलि महर्षिः योगसूत्रं तथा महाभाष्यं विरचितवान् इति श्रूयते। अतः तस्य सम्बन्धः अस्ति एव। ये योगाभ्यासं कर्तुम् इच्छन्ति निश्चयेन संस्कृतं पठन्तु, मूलग्रन्थान् पठित्वा इतोपि तस्य प्रयोजनं प्राप्नुवन्तु इति उक्त्वा अद्यतन पाठं पश्यामः। अत्र एतस्मात् पूर्वं मोहन महोदयः प्रश्नद्वयं पृष्टवान् अस्ति। इरावती तथा मालविका एतयोः नाम्नः विशेषविषये, नाम्नः अर्थः किमपि अस्ति वा, किमर्थं तथा अस्ति इति। संस्कृतभाषायां तु अनर्थः अथवा अर्थहीनः किमपि नास्ति, अमन्त्रम् अक्षरं नास्ति इति वदामः, तत्रापि तथैव। तत्र
विपासा च शतद्रश्च चंद्रभागा सरस्वती इरावती वितस्ता च सिन्धुदेवनदी तथा इति महाभारते अस्ति। इरावती इति नदीभेदः, तद् एकः अर्थः। अनन्तरं वटपत्रीवृक्षः तदपि इरा इति तस्य अस्ति, तस्य नाम इरा विद्यते अस्य इति, तथा किन्तु इरावती इति तु नद्याः नाम अस्ति, अतः अर्थपूर्णमेव अस्ति। अनन्तरं मालविका, मालवेषु जाता। Malava is even in this present day Bharate. Malava probably it belongs to the region of Madhya Pradesh, which is near Rajasthan, and even from this end Maharashtra. That region is Malava Deshaha. Tatratya Kanya Malavika Bhavati. मैथिली भवति जानक्याः, वैदेही विदेह प्रान्तस्य पुत्री, विदेह तत्र भवा इति, तत्रत्या तद्देशे जाता इति, अतः अत्र मालविका। अनन्तरम् इरावत्याः नाम्नः विषये उक्तवती। अनन्तरं तद्दिने अनन्तरं तत्र शिक्षकविषये किमपि पृष्टवती एका भगिनी, तत्तु उक्तवती सन्धि तत्र तदा एव वक्तव्यम् इति आसीत्। शिक्षकः शिक्ष्यते, तत्र विद्याग्रहणम् इति अर्थः अस्ति। अतः अत्र शिक्षक इति यद् अस्ति, सन्धिच्छेद शिक्षकः अस्मि इति यदा वदति, तत्र सन्धिच्छेद विषये विद्यां गृह्णन् अस्मि इति अर्थः भवति। अन्यदेकं किमपि कृतवती अत्रैव उपरि, अत्र सन्धि पदच्छेद समये पश्यन्तु, अत्र प्रमाणीकृत्य व्याधजनगीतरक्तया हरिण्या इव, क्षम्यतां तद्दिने तत्र पाठान्तरे मम पुस्तके हरिणी इव किमपि अन्यद् आसीत्, अतः अत्रापि तृतीया विभक्तिः नासीत्, व्याधजनगीत पाठान्तरे भिन्न आसीत्। तत् पठित्वा अहं हरिणी इव इति तद्दिने उक्तवती, हरिण्या इव, तदा अत्र गुणसन्धिः भवति, समीचीनं भवति। तद्दिने वक्तव्यमिति मम मनसि आसीत्, अतः अस्तु अद्यतन एतत् पश्यामः। असङ्खता इति वदति। इरावती विश्वसनीयोऽसि, मया न विज्ञातम् एतादृशं विनोदवस्तु आर्यपुत्रेण उपलब्धम् इति, अन्यथा दुःखतरमेवं न करोमि। सा वदति, अहं यदि किञ्चिदपि जानामि, भवतः मालविकारूपेण एतादृशी सुन्दरी विनोदवस्तुरूपेण भवान् प्राप्तवान् अस्ति इति यदि किञ्चिदपि तद्विषये जानामि स्म, तदा मध्ये एवं न आगच्छामि स्म, अन्यथा दुःखतरमेवं न करोमि, मम आशयः नास्ति इति वदति। तदपि किञ्चित् वक्रोक्त्या, काकुस्वरः इति, इट्स् चेञ्जिङ्ग् द वाय्स् इन् अ वेरि सर्कास्टिक् वे, तद् सर्वं काव्ये भवति, काकुस्वरः इति भवति। दट् मीन्स् वाय्स् मॉड्युलेशन् अकार्डिङ्ग् टु द सिचुएशन्। तदा विदूषकः वदति, किं भवति किञ्चित्, मा तावदत्र भवति, अत्र भवतो दाक्षिण्यस्य उपरोधं भण्णतु, तथा न वदतु भट्टिनी, यतः अत्र भवतः अग्निमित्रस्य भवत्याः दाक्षिण्योपरोधम् इति तथा तस्य किमपि बाधा जाता इति न वदतु। समापत्तिदृष्टेन देव्याः परिजनेन संकथापि यदि अपराधी स्थाप्यते अत्र त्वमेव प्रमाणम्। समापत्ति अकस्मात् दृष्टेन सः किं कृतवान्, विदूषकः इरावतीं प्रतिवदति, भवत्याः प्रतीक्षायाम् आसीत् अग्निमित्रः, भवती विलम्बेन आगतवती, तस्मिन् समये एव मालविका तथा बकुलावलिका
मालविका अशोकदोहदार्थं वृक्षस्य समीपम् आगतवती। तस्याः चरणालङ्कारं कर्तुं वकुलिका अपि आगतवती। तयोः ताभ्यां साकं महाराजः एवमेव किञ्चित् समयः विनोद वार्तालापेन एवं कर्तुं सः एवं संकथा, इट्स् अ वेरी पेटी टाक्, मियर् टाकिंग इति तथा वदत्। विनोद वार्तालापः तावदेव। तद् यदि अपराधी स्थाप्यते, यदि भवती महाराजम् अपराधस्थाने भवती स्थापयति, त्वमेव प्रमाणम् इति तत्रापि काकुस्वरः, इट्स् अ वेरी सर्कास्टिक् रिमार्क् टेलिंग केवलं भवती एतद् अपराधः इति वदति, प्रायः अन्ये ये केऽपि एतस्य विषये जानन्ति, शृण्वन्ति, ते एषः अपराधः इति न वदन्ति। अतः अत्र त्वमेव प्रमाणम्, भवत्याः एव अन्तिमनिर्णयः, भवत्यै यथा रोचते तथा करोतु इति वदति। एतस्याः कोपः वर्धितः। ननु संखता नाम भवतु, कियन्तं कालम् आत्मानम् आयासयिष्यामि। सा वदति, अस्तु किं वदति भवान्, संखता नाम, अस्तु अग्रे करोतु, प्रोसीड् अथवा गो अहेड, एतदेव अनुवर्तयतु, मम किञ्चित् चिन्ता एव नास्ति, संखता नाम भवतु। कियन्तं कालम् इत्युक्ते अहं किमर्थं कति कालपर्यन्तम् आत्मानम् आयासयिष्यामि, why should I torture myself about these petty things? It's a mere talk, isn't it? Let it go on. रुष्टा सातीव क्रुद्धा प्रस्थिता। ततः गन्तुं सा, रभसेन गन्तुं सा सन्नद्धा। राजा किं करोति, तामेव अनुसरन् प्रसीदतु भवति, किञ्चित् प्रसन्ना भव, कुपिता क्रोधं त्यजतु, प्रसीदतु इति वदति। करणीयमेव, सापि पत्नी एव, अतः राजा एवं करोति। इरावती रशना सन्दित चरणा व्रजत्येव। सन्दित इत्युक्ते बद्ध इति, रशना इत्युक्ते मेखला, तद् यत् द गर्ल, रशना, मेखला, काञ्ची इत्यादि एतस्य पदस्य समानार्थकपदानि। रशना सन्दित चरणा व्रजति एव। Actually, the force in which she is walking, the girl comes down and it's obstructing her feet. Rashana sandita charana, that has come down. Tat adaha agatah asti. Mekhala swasthanat chuta asti. Tad adaha pada samipe agatam asti. Tathaiva sa agre gantum prayatnam karoti. Sundari nashobhate pranayijana nirapekshata. प्रणयीजनः इत्युक्ते स्वस्य विषये वदति, हे सुन्दरी प्रणयीजन निरपेक्षा न शोभते। निरपेक्षता इत्युक्ते मम उपेक्षां कृत्वा, यू हैव बीन डिसरिगार्डिंग माय रिक्वेस्ट, प्रणयीजनः अहम्, आई एम योर बिलवर्ड, एवं न करणीयं, न शोभते, तन्न योग्यम्, उचितम्। षठ अविश्वसनीय हृदयोऽसि। Shatha iti, Shatha is a rogue, a wretch, it's a harsh word. Shatha avishwasaniya hridayosi. Kidrishaha purushaha bhavan bhavati kinchidapi vishwasaha na karaniyah eva tadrashaha purushaha bhavan evam vadati. Yeshaha kim Shatha iti va vadato yat kimapi vadato idanim kathamapi iravatyaha क्रोध, ईर्ष्या तत्सर्वं तादृश भावनाः न्यूनीकरणीयाः इति महाराजः चिन्तयति। षठ इति मयि तावदस्तु ते परिचयवत्यवधीरणा प्रिये चरणपतितया न चण्डतां विसृजसि मेखलयापि याचिता। षठ इति मयि तावदस्तु ते परिचयवत्यवधीरणा प्रिये चरणपतितया न चण्डतां विसृजसि मेखलयापि याचिता। तावत् अस्तु, तत्र सन्धिः अस्ति।
परिचयवती अवधीरण, परिचयवती अवधीरण एण् सन्धिः अस्ति। अनन्तरं विसृजसि मेखलया अपि तत्र सन्धिः, तावदेव। अन्वयं वदामि। प्रिये, तां सम्बोधयति मालविकां, प्रिये परिचयवती मयि तावत् षठ इति ते अवधीरण अस्तु। एकं वाक्यं भवति। प्रिये परिचयवती, परिचयवती तद् ह्रस्वः अस्ति। परिचयवती मयि तावत् षठ इति ते अवधीरण अस्तु। चरणपतितया मेखलया याचिता अपि चण्डतां न विसृजसि। द्वितीयार्धस्य पुनः वदामि। चरणपतितया मेखलया याचिता अपि चण्डतां न विसृजसि। सः वदति, यत्किमपि भवति मां येन पदेन मां भर्त्सितुम् इच्छति करोतु, नाम चिन्ता नास्ति। किन्तु भवत्याः शरीरे मेखला भवत्याः एव, तद् चरणपतिता अस्ति, तस्याः विषये अपि किमर्थं क्रोधः इति पृच्छति। ओ डियर वन, let your slight indicated by the word rogue, that is shatha, be shown towards me, who am so familiar with you. Parichayavati mayi iti saptamyam asti. Let it be, or whatever you want to, whichever word you want to indicate me, let that be, so be it towards me, who am so familiar with you. But o तत्र चरणपतितं चण्डता अस्तु। ओ wrathful one, kupita sundari, you do not give up your anger, even though entreated by your girdle lying prostrate at your feet. चतुरः महाराजः किमपि कथमपि इरावतीं प्रसन्नां कर्तुम् इच्छति। अतः अस्तु, मम विषये कोपः अस्ति वा, यत्किमपि यदिच्छति तद् वदतु, चिन्ता नास्ति। किन्तु मेखला तु भवत्याः अतीव प्रिय आभरणं, तस्य विषये किमर्थम् एवं करोषि त्वम् इति। प्रिये परिचयवती, परिचयवान्, अहम् अतिशयेन परिचयवान्, अहं भवत्याः प्रियः प्राणवल्लभः इति मयि षठ इत्युक्ते किं? षठ इत्युक्ते यः गुप्तरूपेण अप्रियकार्यं करोति सः षठः भवति। गूढविप्रियकारी इत्येव तस्य अन्य अर्थः। मां षठ इति वदति वा? तिरस्कारः अस्तु, तावत् अस्तु इत्युक्ते तद्विषये चिन्ता किञ्चिदपि नास्ति मम। तत्र अन्यत् कारणम् अपि अस्ति। कस्य विषये एवं वक्तुं शक्यते? महाराज्ञ्याः, अनन्तरं महाराज्ञी न सा, केवलं पत्नी, राज्ञी, राज्ञ्याः महाराजस्य च उभयोः परिचयः अतिशयेन अस्ति। एकं सुभाषितम् अस्ति, येषां विषये अतिपरिचयः अस्ति तदा एवमेव तद् अनादरः, कन्नडभाषया हित्तल्ल मद्दल्ल एवम् अस्ति। संस्कृतभाषायामेव एकं सुभाषितम् अस्ति, अतिपरिचयाद् अवज्ञा सन्ततगमनात् अनादरो भवति, मलये भिल्लपुरन्द्री चन्दनतरुकाष्ठम् इन्धनायते इति। मलयपर्वते किं? सर्वत्र चन्दनवृक्षाः भवन्ति। तत्र व्याधस्य पत्नी सा किमपि पाकं कर्तुम् इच्छति। तस्याः किं तत्र श्रीगन्धचन्दनवृक्षः अस्ति इति किं तस्याः बहु एतत् आदरः अस्ति वा? एतद् इन्धनवत्
तद् she takes it like just like any other firewood. इन्धनायते तद् चन्दन तरुः तथा अतिपरिचया अवज्ञा भवन्ति जनाः किम् अनादरस्य पात्रं भवति। अत्र तु महाराजस्य सर्वदा तत्रैव राजप्रासादे तयोः परस्पर वार्तालापः सर्वं प्रतिदिनं प्रायः भवति एव। अतः अतिपरिचयात् यत्किमपि भवति मम विषये वदतु, शट इति वा वदतु, अन्यत् किमपि वा वदतु, चिन्ता नास्ति। किन्तु एतद् युक्तमेव। अनन्तरं चरणपतितया मेखलया याचितापि चण्डतां न विसृजसि। किन्तु किं चरणपतितया मेखलया रशना मेखला उक्तवती गर्ड्ल इति याचिता अपि। याचिता इत्युक्ते प्रार्थिता। सः तस्याः अधः पतति खलु, कटिभागात् अधः पतति। तं पतनं सः किं वदति, सा मेखलापि प्रार्थयन्ती अस्ति इव इव तथा अस्ति इति वदति। प्रार्थिता अपि त्वं चण्डतां न विसृजसि। किमर्थम् एतादृश पुनः अवधीरणम् अथवा तिरस्कारं तद्विषये किमर्थं करोषि, न विसृजसि, किमर्थं न मोचयसि इति पृच्छति। तस्याः तद् मेखला विषये अपि इदानीं कोपः। इयमपि हताशा त्वामेव अनुसरति। सा रशनामपि तर्जयति। इयं तदपि स्त्रीलिङ्गे अस्ति, पश्यन्तु। कवेः चमत्कारः एवमेव। तत्र अशोकः वृक्षः, वृक्षस्य अग्निमित्रस्य तद् कदाचित् यदा सः पद्यं वदति, अशोकस्य चरणताडनं भवति, ममापि करोतु, वृक्षस्य मम, तत्र पुल्लिङ्गः। अत्र मेखला, अनन्तरं अत्र एवं किं याचितां तादृशपदानामेव प्रयोगः अस्ति। अनन्तरं तस्य अधः पतनमपि यथा महाराजः तस्याः चरणं तत्र पतितुमपि सः सिद्धः अस्ति, साष्टाङ्ग नमस्कारं कर्तुमपि सिद्धः अस्ति। मम एव अस्ति तस्याः स्थितिः इति। हताशा त्वामेव अनुसरति। सा वदति हताशा, अगेन् दट्स् स्लाङ्ग् इत्युक्ते एतस्याः अपि रेच्ड् वन् इति वदामः खलु। त्वामेव अनुसरति इत्युक्ते यथा भवान् करोति, पुनः पुनः प्रार्थनां कृत्वा एवं अग्रे गन्तुम् अवरोधं करोति, तथैव एषा अपि कुर्वती अस्ति। रशनाम् आदाय अनन्तरं this scene, it shows the pitch to which her intoxication and irritation had worked her up. So she merely wished to strike up at the impulse of anger, but did not. सा किं कर्तुम् इच्छति, रशनाम् आदाय राजानं ताडयितुम् इच्छति। तस्याः कोपः तत्र गतः अस्ति तथा, अतः सा हस्ते आदाय अथवा तथैव पादेन ताडयितुं सा प्रयत्नं करोति, केवलं नटनं तथा। अत्र अन्यत् किमपि, the king in an artistic manner draws the attention of Iravati to her slipping girdle and at the same time presses his suit. Punah punah prasanna bhava iti. You may show, that is, let there be your disregard for any entreaties because you consider and call me a shata. It doesn't matter much as being directed against me because of that familiarity. But you should at least not disregard the entreaties of your girdle as it is your अत्र क्षम्यतां, तदा किम् उक्तवती, मेखला स्त्रीलिङ्ग इति उक्तवती खलु। एषः अग्निमित्रस्य आशयः किं, मेखला सखी इव याचिता, मेखलयाः अनन्तरम् इरावत्याः,
मेखला इस् आल्सो स्त्रीलिङ्गपदं भवति अपि तया याचिता सखीव सा प्रार्थिता so at least you should not disregard her in the sense we don't address usually in English as her atra tu taya yachita prarthita api you should not do this your constant companion yesha tu भवती तु सर्वदा मेखलया अलङ्कृता शोभते अतः इदानीं तस्याः विषये किमर्थं कोपः इति पुनः तस्य यत्किमपि कर्तुम् इच्छति सः इदानीं कथमपि यतः इरावती यदि क्रुद्धा भवति तदा तस्य मालविका पुनर्दर्शनं मेलनं किं पुनः दर्शनमपि अशक्यं करोति इरावती गच्छति धारिणीं वदति एवमेव एकस्यानन्तरम् एकाः घटनाः सम्भवन्ति तद् महाराजः जानाति अतः सः पुनः पुनः अनुनयेन तां सान्त्वयितुं प्रयत्नं करोति पूर्वतन पद्यम् अपरवक्त्रम् इति अपरवक्त्रं कथं भवति इत्युक्ते प्रथमपादे 11 द्वितीयपादे 12 अर्धसमवृत्तम् 11 12 11 12 पठनसमयेपि अतः एव किञ्चित् यदा समान अक्षराणि भवन्ति चतुर्षु पादेषु अक्षरसंख्या समाना भवति तस्य गतिः भिन्ना भवति अत्र पुनः भिन्ना भवति इदानीं वदति बाष्पासारा हेमकाञ्ची गुणेन श्रोणीबिम्बादव्यपेक्षाच्युतेन चण्डी चण्डं हन्तुमभ्युद्यतामां विद्युद्दाम्ना मेघराजीव विन्ध्यम् बाष्पासारा हेमकाञ्ची गुणेन श्रोणीबिम्बादव्यपेक्षाच्युतेन चण्डी चण्डं हन्तुमभ्युद्यतामां विद्युद्दाम्ना मेघराजीव विन्ध्यम् अन्वयं पश्यामः श्रोणीबिम्बात् तत्र सन्धिः द्वितीयपादे श्रोणीबिम्बात् अव्यपेक्षाच्युतेन पेक्षात् च्युतेन चण्डी चण्डं हन्तुम् अभ्युद्यता मां विद्युद्दाम्ना मेघराजी इव तत्रापि सन्धिः अस्ति विन्ध्यम् सन्धयः सुलभाः एव सन्ति तत्र काठिन्यं नास्ति गद्यभागे वाक्येषु यदा दीर्घवाक्यानि भवन्ति तत्र किञ्चित् पठितुं सौलभ्यम् एवं पदविभागं कुर्मः चेत् अर्थावगमनं सुलभं भवति अस्तु अत्र प्रथमपदं बाष्पासारा चण्डी श्रोणीबिम्बात् अव्यपेक्षाच्युतेन हेमकाञ्चीगुणेन मां हन्तुम् अभ्युद्यता चण्डं हन्तुम् एवं स्वीकर्तुं शक्यते मां चण्डं हन्तुम् अभ्युद्यता मेघराजी विद्युद्दाम्ना विन्ध्यम् इव अत्रापि उपमालङ्कारः अत्र शालिनी वृत्तम् 11 अक्षराणि सन्ति प्रतिपदेषु समानाय एतद् वृत्तम् पुनरेकवारम् अन्वयं वदामि यदि भवन्तः तत्र लेखितुम् इच्छन्ति बाष्पासारा चण्डी मां चण्डी श्रोणीबिम्बात् अव्यपेक्षाच्युतेन मां चण्डं हन्तुम् अभ्युद्यता हेमकाञ्चीगुणेन उक्तवती खलु बाष्पासारा चण्डी श्रोणीबिम्बात् अव्यपेक्षाच्युतेन हेमकाञ्चीगुणेन मां चण्डं हन्तुम् अभ्युद्यता मेघराजी विद्युद्दाम्ना विन्ध्यम् इव इव अस्ति दृश्यते एवम् अध्याहारः ऊहा करणीया
अस्तु बाष्पासार वदामः बाष्पाणाम् आसारः आसार is showering she might be crying now insult shock everything very in a very helpless situation this lady in a passion shedding tears profusely is prepared to strike me with the string of her golden girdle slipped down. And how is it? It is like a row of clouds pouring down vapory showers of water and ready to strike the Vindhya mountain with a streak of lightning. पश्यामः किं किम् इति कस्य किम् इति महाराजः आत्मानं विन्ध्यपर्वत इति यतः महाराजः सः विन्ध्यपर्वत इव पर्वतसदृशः सः महाराजः विन्ध्यपर्वत इव अनन्तरं सा चण्डी मेघराजी इव इरावती हेमकाञ्ची गुणः तस्याः रशना मेखला अस्ति खलु तस्य हेमकाञ्ची गुणः इत्युक्ते हेमस्वर्णस्य सा तु राज्ञी अतः सर्वं स्वर्णमयमेव कनकाभरणैः भूषिता हेमकाञ्ची गुण तस्य विद्युत् सौदामनी भवति खलु लैट्निङ्ग् तथा अत्र तुलना कृता अस्ति इत्युक्ते ड्यूरिङ्ग् द थण्डर्स्टार्म् शवर् लैट्निङ्ग् and a cloud gathering in the sky everything happens so tasya etat uktam asti bashpasara bashpam ityukte ashru dhara tadeva asara iti showering iti uktavati ashru varsha eva asti ashru varsha chandi atyanta kupita asti atyanta kopa इयम् इरावती इत्युक्ते सा तस्याः विषये वदति श्रोणीबिम्बात् नितम्बमण्डलात् तस्य कटिप्रदेशात् अधः पतितः अनन्तरम् अव्यपेक्षाच्युतेन किमर्थं तथा अव्यपेक्षा इत्युक्ते तस्य व्यपेक्षा इस् द केर् आर् रिगार्ड् अव्यपेक्षा केर्लेस्लि इत्युक्ते तस्याः तद्विषये किञ्चिदपि अवधानम् एव नास्ति तथा कोपप्रस्थानकारणेन च्युता इत्युक्ते गलिता अधः पतिता हेमकाञ्चीगुणेन सुवर्णमेखलया चण्डम् इत्युक्ते अतीव उग्ररूपेण अथवा तत्र अर्थद्वयमपि भवति चण्डं हन्तुमुद्यत इत्युक्ते अपराधिनं मां हन्तुमुद्यत इत्यपि भवति अथवा अतीव उग्ररूपेण हन्तुम् उद्यत मां हन्तुं प्रवृत्ता अस्ति तत् कथम् अस्ति पुनः बाष्पासार पुनः तस्य यत् जलदः इति वदामः मेघस्य जल बिन्दुभिः युता मेघपङ्क्तिः तद् यदा वर्षायाः पूर्वं तद् घन इति इट् विल् बि डेन्स् वित् वाटर् तादृशमेघः मेघपङ्क्तिः सौदामनी गुणेन हेमकाञ्ची गुणेन तत्र किं भवति तत्र लैट्निङ्ग् भवति सौदामनी गुणेन यथा विन्ध्यपर्वतं हन्ति यूजुअली पर्वतानां भयं वज्रः इत्यत्र अस्ति सुभाषितमेकं पर्वतानाम् अन्यस्मात् भयं नास्ति एव केवलं वज्राणां भयं तत्र वज्र सौदामनी अनन्तरम् एतत् अन्यत् किम् उक्तवती विद्युत् एतत् विन्ध्यपर्वतं यथा हन्ति तथा मां ताडयेत् इति तस्य संभावना सा ताडयितुम् अपि न इच्छति केवलम् अकस्मात् मेखला अधः पतति एतत् सर्वं महाराजस्य संभावना आर् अजम्पशन् एवं सा कर्तुम् इच्छति तत् कथम् अस्ति इत्युक्ते आकाशे यदा सर्वं मेघपङ्क्तिः अस्ति विद्युत् अस्ति पर्वतं यथा ते
ताडयन्ति तथा एषा मां ताडयितुम् उद्युक्ता सिद्धा इति वदति। तद् यदा वदति महाराजः, इरावती इतोपि सा क्रुद्धा भवति। किं मां भूयोऽप्यपराधां करोषि इति सरशन हस्तम् आलम्बे। एवं वदन्ति सा किं करोति? रशनं हस्ते, she takes it in her hand. Here first fault was प्रथमा पुनः भूयोऽपि अपराधं करोषि वा इत्युक्ते तस्याः आशयः कः? प्रथमं किं जातं? द्वयोः यदा मालविकायाः हस्तं गृहीत्वा सः किमपि स्पर्शामृतेन कुरु इति एवं किमपि वदन् आसीत्, तदा मध्ये एषा प्रविष्टवती। सः एकः प्रेमिणां मध्ये अपराधं कृतवती प्रविश्य। इदानीम् अहं तु ताडयामि वा न जाने। इदानीं पुनः मां ताडयितुम् उद्युक्ता अस्ति इति मम विषये वदन् भूयोऽपि मामेव अपराधिनं करोषि वा इति सा मास्तु मास्तु इति मनसि एव चिन्तयित्वा तद् रशनां हस्तम् आलम्बते, हस्ते स्वीकरोति। पुनः यत्र यत्र महाराजः वदति तत्सर्वं पद्यरूपेण एव अस्ति। अपराधिनि मयि दण्डं संहरसि किमुद्यतं कुटिलकेशि, वर्धयसि विलसितं त्वं दासजनायात्र कुप्यसि च। अपराधिनि मयि दण्डं संहरसि किमुद्यतं कुटिलकेशि, वर्धयसि विलसितं त्वं दासजनायात्र कुप्यसि च। अत्र आर्या छन्दः। कुटिलकेशि तस्याः संबोधनं। कुटिलकेशि अपराधिनि मयि उद्यतं दण्डं, कुटिलकेशि अपराधिनि मयि उद्यतं दण्डं किं संहरसि? त्वं विलसितं वर्धयसि दासजनाय अत्र कुप्यसि च। त्वं विलसितं वर्धयसि दासजनाय अत्र कुप्यसि च। अस्तु, केवलं तस्य पुनः एकत्र सुन्दरी इति वदति, अन्यत्र चण्डी इति वदति, इत्युक्ते कुपिता इति। अत्र कुटिलकेशि, कुटिला इत्युक्ते she must be having curly hair. कुटिलकेशि, सरलाः न केशः, कुटिलाः। So he says, why do you withdraw the intended punishment from me, who am guilty? O curly haired one, you increase your gracefulness and still you are angry with this slave of yours. That means you appear more charming to my eyes, and aham tu bhavatyaha sevakaha dasaha, sevakaha iti na dasaha, tat padam पश्यतु। संस्कृतभाषायां सेवकः इति पदं यद्यपि अस्ति, दासः इतोपि तत्र सुयुज्यते। आत्मगतम् एवं वदति, हे कुटिलकेशि, कुटिल अराल तत् समानार्थकपदानि। यस्य केशाः कुटिलाः सन्ति तदपि सौन्दर्यलक्षणं। सुन्दरी तत्सर्वं भिन्न भिन्न प्रकारेण संबोधयन्ति। हे अरालकेशि अथवा कुटिलकेशि, अपराधिनि मयि, अहं कीदृशः अपराधं कृतवान्, अहम् अपराधी, अहम् अपराधिनि इति अपराधी शब्दस्य सप्तम्याम् अस्ति। कृतापराधे मयि, उद्यतं दण्डं किं संहरसि, तस्य सः किं
सम्भावितवान्, ऊहां कृतवान्, सा रशनया एव मां ताडयति इति सः एवं ऊहां कृतवान् आसीत्। अतः कृतापराधे मयि रशनया ताडनरूपं किम् उद्यतम् इत्युक्ते सा किमपि कर्तुम् उद्यता आरब्धवती आसीत्। किमर्थं संहरसि इत्युक्ते तस्मात् कार्यात् किमर्थं निर्वर्तयसि, why do you stop or why do you stop एव, किमर्थं न करोषि, एवं कारणेन विलसितं वर्धयसि, एवं दण्डात् न प्रहारेण विलासं वर्धयति इत्युक्ते भवत्याः सौन्दर्यम् इतोपि वर्धितम्। अहं तु चिन्तितवान् भवती मां ताडयति इति, भवती न ताडितवती, पुनः भूयात् मामेव अपराधिनीं वदति इति सा इरावती उक्तवती। इत्युक्ते तस्याः कोपः वर्धितः। विलसितम् इत्युक्ते पुनः भवत्याः कोपः विलसितं वर्धयसि, भवत्याः विलासं, शृङ्गारविलासम् इतोपि अधिकं करोषि त्वम्। अत्र दासजनाय कुप्यसि च। अनन्तरम् अन्यत् किं करोति, अहं तु भवत्याः दासः, मयि पुनः भवत्याः कोपः अधिकः जातः मम विषये इति। अत्र किमस्ति, नूनमिदानीम् अनुज्ञातम्, एवं पादयोः पतति। तत्र किं करोति, अनुज्ञातम् इत्युक्ते असंशयम्, एतद् मया करणीयमेव, श्योर्लि ऐ एम् अलौड् टु डू दिस् इति एवं स्व आत्मानम् उक्त्वा, अहं तु अपराधं कृतवान्, भवती मां दण्डं न ददाति, ददातु इति पादयोः पतति। अत्र जयदेवस्य गीतगोविन्दे कृष्णः, तत्र तु एतादृश अष्टविधनायिकाः अपि भवन्ति। एकत्र स्मरगरलखण्डनं मम शिरसि मण्डनं मदनकदनारुणे मयि सपदि दारुणे मुञ्चयतु मानमनिदानम्। एतस्य प्राणाष्टपदी इत्येव। सः वदति, मम शिरसि एतद् भवत्याः चरणं मण्डनं तदेव अलङ्कारं भवतु। स्मरगरलखण्डनं मम शिरसि मण्डनं मदनकदनारुणो मयि सपदि दारुणो मुञ्चयतु मानमनिदानम्। अष्टादशतमे अष्टपद्यामस्ति एतस्य। तत्प्रिये चारुशीले इति एवम् अग्रे तस्य अनुपल्लविः तथा भवति चरणः। एतस्य सः तस्य कारणं किम्, अग्निमित्रस्य एषः प्रणयकलहः, एषा कुपिता अस्ति, अतः यथा कथञ्चित् तस्याः मनः तोषयित्वा प्रसन्नां करोमि, पुनः सा दौलारोहणम् इच्छति, तत्सर्वं करोमि इति तस्य चिन्ता। अद्य प्रायः समापयितुं शक्यते यदि प्रश्नाः अधिकाः न सन्ति चेत्। अस्तु, इरावती। न खल्विमौ मालविकायाश्चरणौ यौ ते स्पर्शदोहदं पूरयिष्यतः। सा वदति, पादौ ग्रहीतुं सः सिद्धः अस्ति, अतः सा इरावती पुनः महाराजस्य एकैककार्यमपि तस्याः कोपवर्धने कारणीभूताः भवन्ति। न खलु इमौ सन्धिः, न खल्विमौ मालविकायाः चरणौ, कीदृशौ चरणौ, यौ चरणौ ते स्पर्शदोहनं पूरयिष्यतः। मालविकायाः चरणस्य कार्यद्वयमस्ति। एकं तु धारिण्या सा आदिष्टा दोहदं करोतु इति। द्वितीयं किं, भवान् उक्तवान् स्पर्शामृतेन मां ताडयतु इति। यथा अशोकवृक्षस्य अपेक्षा अस्ति, दोहद अस्ति, ममापि अस्ति, अतः मामपि भवत्याः चरणेन ताडयतु इति उक्तवान् सः। तत्तु इरावती श्रुतवती, यद्यपि सा अन्यत्र आसीत् समीपे एव, सा प्रकटिता न भवति, किन्तु तत्रैव गुल्मान्तरे स्थित्वा निपुणिका अपि च सा
तत्र महाराजस्य मालविकायाः वार्तालापं सर्वं सा श्रुतवती। अतः इदानीं पुनः वदति, न खलु इमौ मालविकायाः चरणौ, किमर्थं मम चरणौ स्पृशति अथवा मम पादयोः पतति, एतौ मालविकायाः चरणौ न। यौ इत्युक्ते चरणौ निर्दिश्य वदति, यौ यस्याः चरणद्वयं, यस्याः मालविकायाः चरणौ, ते तुभ्यं स्पर्शदोहदं पूरयिष्यतः। भवान् उक्तवान् पूरय, एवम् उक्तवान् मामपि, अहमपि पुष्पितः भवामि। तत्र पुष्पितः इति अर्थम् अहम् उक्तवती, I have not blossomed, I have no happiness, I have been very very depressed, मम अभिलाषं दोहदमपि पूरय इति सः वदति। अतः स्पर्शदोहदं पूरयितुं तस्याः चरणौ स्तः, एतौ मम चरणौ, मालविकायाः चरणौ न इति स सखी निष्क्रान्ता। सा तत्र स्थातुमपि न इच्छति, ततः प्रस्थिता निपुणिकया सह। महाराजः इतोपि तत्रैव सः शिरः उन्नीय न दृष्टवान् एव। एवमेव सा किं करोति, अग्रे तस्याः प्रतिक्रिया का एवं प्रतीक्षन् अस्ति, प्रतीक्षमाणः अस्ति। भो उत्तिष्ठोत्तिष्ठ, मित्रम् उत्थापयति। कृतप्रसादोऽसि। अस्तु अस्तु, सा तु इदानीं अत्यन्त प्रसन्ना नास्ति, कृतप्रसन्ना असि इति विदूषकस्य आशयः किम् इत्युक्ते, इदानीं सा तु गता अस्ति इतः, इतोपि किमपि अनर्थः यथा न सम्भवति। एतस्मिन् सन्दर्भे तस्याः गमनमेव अस्माकं सौभाग्यं। कृतप्रसादोऽसि, you are favored in that, favored that she did not strike you or she just walked away. अतः कृतप्रसादः असि। उत्थाय इरावतीम् अपश्यन्, पश्यति सा तत्र नास्ति एव। कथं गतैव प्रिया, मम प्रिया सा गतवती वा, एवं did she go away, एवं तस्याः प्रायः सत्यं खेदः जातः अस्ति। एवं अग्निमित्रस्य नाटके, समग्र नाटके एकैकस्य पात्रस्य एकैकस्वभावः अस्ति। धारिण्याः अतीव गाम्भीर्यम् अस्ति, मनसि यत्किमपि भावना अस्ति मालविकायाः विषये, ईर्ष्या अथवा सा परिजनाः इति तस्याः विषये महाराजस्य एवं प्रीतिः अस्ति इति यत्किमपि भावना अस्ति, सर्वं न प्रकटयति। एवमेव बहु सूक्ष्मरूपेण, शी इस् वेरी डिप्लोमेटिक् इन् हर् मैनरिसम्स्। तथैव अग्निमित्रः अपि तथैव, सः धारिणीमपि इच्छति, इरावतीमपि इच्छति। द्वयोः राज्ञोः एतत् असमाधानम् अथवा किमपि तादृशभावनां कर्तुं न इच्छति। एवमेव मालविकायाः विषये प्रीतिमपि न त्यजति। स एव खलु मन्मथस्य एतत् चातुर्यं, तस्य कार्यमेव एवमस्ति। अतः किं वदामः, मालविका महाराजः मोहपाशे पतितः। अतः इदानीं विरहाग्नौ सः अतीव सन्तप्तः। अग्निमित्र इति पदस्यापि अग्निः, तस्य मित्रं कः, पवनः, मरुत्। अग्निमित्रः इति तदपि अस्ति। अग्निमित्रः इति प्रायः, किन्तु इतिहासे तस्य नाम एव अस्ति अग्निमित्र इति। And this Shunga dynasty, especially Pushyamitra, Agnimitra's father, he had waged many wars. Some within, like in India, indigenous wars, and some with Indo-Greek. They were called as Yavanas. Actually, they were supported by Buddhists and they were causing lot of trouble. अतः सः तादृश एतत्
Actually, Pushyamitra outthrown the last emperor of Maurya kingdom, Brihadratha. Pushyamitra was the lieutenant at that time, and he became the king. After Mauryan Empire, this Shunga Vamsha was established, and he ruled for 36 years, and that was a golden era. Very, very, everything flourished. Art, architecture, the Sanchi Stupa, so many architectural marvels we can see even today. Philosophy, literature, art, dance, like fine arts, a lot of encouragement were given in those times. Pushyamitrah, Agnimitrah tasya putrah. Saha yadyapi एतादृशकार्ये पितृसमानः न तथापि सः अपि आदर्शपुरुषः एव. मालविकायाः एतत् प्रीतिविषये तद् न्यायं वा एतद् तद्विषये अहम् एतत् चर्चां कर्तुं न इच्छामि. कथा अस्ति एषा काल्पनिकी कथा वा अथवा एवम् इतिहासे आसीत् वा न जाने, किन्तु तत्तु जातं. तथापि सः तस्य महाराजस्य गाम्भीर्यं सः सर्वदा दट् एटिकेसी हि मेंटेन्स् थ्रू औट्. तथा एवमेव तस्य सीमां न उल्लङ्घयति. अतः इदानीं तस्याः अपि खेदः जातः अस्ति. यदा इरावती सख्या सह गच्छति तस्य किञ्चित् खेदः भवति. दिष्टे तस्या विनयस्या प्रसादिता गता. दिष्ट्या दिष्ट्या एतस्या विनयस्य अप्रसादिता गता. दिष्ट्या एतस्य अविनयस्य अप्रसादिता गता. तदावां शीघ्रमपक्रमावो यावदङ्गारको राशिमिव सानुवक्रं न करोति. पुनः एकवारं पठामि. अत्र किञ्चित् न दृश्यते मम. अस्तु. दिष्ट्यै तस्या विनयस्या प्रसादिता गता. तदावां शीघ्रम् अपक्रमावः यावत् अंगारको राशिमिव सानुवक्रं न करोति. दिष्ट्या इत्युक्ते लकीली, फॉर्चुनेटली. पठामि तत्र. अस्तु. विदूषकः इरावत्याः गमनम् अंगारकग्रहस्य विषयम् उक्त्वा, यदा एतादृश विदूषकस्य वाक्यं भवति तदा अतीव विषयाः तत्र भवन्ति. अत्र किं वदति? यावत् अंगारकः राशिमिव सानुवक्रं करोति. तत्र किम् इत्युक्ते, अंगारकः इत्युक्ते मार्स्. अंगार इव. अंगार इस् द बर्निंग कोल. दिस् मार्स् इस् कॉल्ड एस् अ रेड प्लैनेट. अंगारकः राशिमिव सानुवक्रं करोति. सानुवक्रम इस् लाइक ऑब्लिक कोर्स. retrogressively इति लिखितवती अत्र. स किं वदति? I am glad that she has gone without being reconciled with such an impropriety of conduct. यथा सा गतवती तथा. Because let us make off quickly before she returns like the planet Mars retrogressing to the zodiac sign. अत्र पुनः astrological Kalidasa's astrological knowledge. Atra Iravati's return is compared to that of the planet Mars. One similarity between Mars and Iravati, she is red with anger, and the Mars planet is all like many these through the satellite and the astronauts, they have gone and found out both are red planet only. Both are unfavorable. Anantaram kuja doshaha ityeva vadanti.
ये ज्योतिषशास्त्रविषये अधिकं जानन्ति प्रायः ते एतद् वक्तुं इतोपि समीचीनतया वक्तुम् अर्हन्ति इति मन्ये. She is hot tempered and this Angaraka is red, and this astrological belief, kinchit vyatyayah, there is a slight difference between astrology and astronomy. So planet Mars during the revolution around the sun in 760 days, it takes 760 days, once appears to the observer to turn back in a retrograde motion for 60 days, after which it is seen again to resume its regular course. During this period, it is popularly believed to exercise malignant influence on the destinies of men इति अस्ति. तद् एकत्र पठितवती अहम्. अत्र विदूषकस्य आशयः अङ्गारकः यथा पुनः ज़ोडियाक् एतद् सूर्य राशिं तत्र प्रविशति, तथा यदि किमर्थं सः तथा वदति? One reason is Iravati, now she has gone in a fit of anger, very raged lady. Later she may repent for her action, again she might come back. So before that, let us move away from here. Yatha yavad angarakaha sanuvakram rashim iva तथा आवामितः शीघ्रमेव गच्छामः इति वदति. गच्छावः. अहो मनसिज वैषम्यं, मनसिजः मन्मथः. मनसिज वैषम्यम् इत्युक्ते किं कथम् एतद् विचित्रगतिः मन्मथस्य. मन्ये प्रियाहृत मनास्तस्याः प्रणिपातालङ्घनं सेवाम् एवं हि प्रणयवती सा शक्यम् उपेक्षितुं कुपिता. मन्ये प्रियाहृत मनास्तस्याः प्रणिपातालङ्घनं सेवाम् एवं हि प्रणयवती सा शक्यम् उपेक्षितुं कुपिता. क्षम्यतां, समयः अतीतः. अस्तु, एतत् श्लोकस्य अर्थम् अनन्तरं तृतीय अङ्कस्य अन्य विशेषान् परश्वः वदामि प्रश्नान् दृष्ट्वा. मालविका इति सा मुत्तुस्वामी दीक्षितर्, तेषां सर्वाः कृतयः संस्कृतभाषया एव विरचिताः सन्ति. तत्र बदरी वनमूलनायिका सहिता इति तद् अस्ति इति सा उक्तवती अस्ति. धन्यवादाः भगिनी. फेमिलियारिटी ब्रीड्स् कण्टेम्प्ट्, सत्यं तत् सर्वत्र वयं तु अनुभूतवन्तः एव. तत् सर्वदा तथैव कस्यापि गृहे एव कस्यापि श्रेष्ठतां न गणयामः एव. तस्य स्वर्गगमने वा अनन्तरम् अथवा दूरं गच्छति वा तदा एव तत्सर्वं वयं तद्विषये चिन्तयामः. सर्वेषां विषये तथैव भवति. And one more thing about history, भारतीय इतिहासः अत्यन्त रोचकः अस्ति. दौर्भाग्यवशात् पठनसमये सर्वेषाम् अस्माकं प्रायः एषः एव अनुभवः. इतिहास भूगोलस्य तादृश एतत् प्रामुख्यं न दत्तमेव. तत्रापि घटनानाम् असत्य निरूपणं तत्सर्वम् उक्त्वा इतिहासः इत्युक्ते तद् very boring. History means nobody except if he is if he has a very good teacher, or if he is with his own interest, if he has done some study, then only those people might have enjoyed. इदानीं यदा एतद् मालवदेशः कुत्र अस्ति किञ्चिदपि न जानीमः एव. कुत्र किम् अस्ति, एकैकस्य राजवंशस्य कुत्र तेषाम् इदानीं भोजस्य वा अथवा शुङ्गवंशे वंशीयानां राज्यभारः कथम् आसीत्, किं पूर्वं के राजानः आसन्,
पठितवन्तः किन्तु it was in a very boring way, just to remember the wars that they fought, so many dates. History had become a very too tedious to remember, and enjoy that we didn't enjoy, we didn't relish those lessons. इदानीं एवं भवति, सत्यं करणीयम् आसीत् इति किं चिन्ता नास्ति, इदानीमपि बेटर् लेट् देन् नेवर्। पश्यामः, अस्माकं देशस्य इतिहासं पुनः पठामः। अस्तु, शान्तिमन्त्रेण समापयामः। परश्वः एतस्य अङ्कस्य प्रमुखांशान् वदामि। अन्तिमश्लोकः एकः अस्ति, तदपि वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः। शुभरात्रिः। पुनरेकवारं स्मारयामि, ये योगमित्राणि सन्ति तान् उद्दिश्य वदन्तु, संस्कृतमपि पठन्तु, यतः योगासने आसनानां नामानि, तत्र श्लोकः, तत्सर्वं संस्कृतेन अस्ति। and it doesn't belong to any particular region, religion, caste, nothing. अस्माक योग प्राणस्येदं वशे सर्वं, they are all universal prayers that talks about the body, breath and other things. अतः संस्कृत, because संस्कृत मातुः बहु so many tags, that are unwanted tags to this संस्कृत भाषा. अतः योगं यदि इच्छन्ति, संस्कृतमपि इच्छेयुः एव। संस्कृतज्ञानेन योगज्ञानम् इतोपि वर्धते, तदपि प्रयत्नं कुर्वन्तु। शुभरात्रिः। मिलामः।